श्लोकाः अनेके रचिताः परन्तु सभायां ऐदं प्राथम्येन प्रस्तुति क्रियते आदौ विनयप्रस्तावः वाल्मीकेर्भणिभिः महेन्द्रकरिणः गाथाविगृह्णा ननु काल्यादासवचो विलासतुलना केशा सुराश्वस्य वै अन्या नन्दनपक्षिणां कलरवः माघादिवाग्वैखरी मत्काव्यं तु अवरं ह्यलर्कभटितं वाचां वृथा ग्लापनम् अलर्को नाम उन्मत्तश्वा इत्यर्थः स्वस्य अर्थः अस्ति तस्य मुनिः अपि अस्ति अतः मम वाक् मम वाणी काव्यमयी वृथा ग्लापनमपि स्यात् तथापि साहसं करोमि एकं पञ्चकं श्रावयितुम् उन्नम्य दृष्टम् इति विषये कदाचित् अत्र अनेके काव्यविषयाः स्वीकृताः विमान प्रवासः मेघः अत्रत्य सौन्दर्यम् इत्यादि मम तु काव्यवस्तु अस्ति काकः कदाचित् उन्नम्य दृष्टं मया कश्चित् काकः लक्षितः तदुपरि मेघः तदुपरि वियत् तद्विषये श्लोकः श्लोकपञ्चकम् उन्नं यदृष्टं गगनं विशालं यस्य त्वदः काचन मेघशृङ्का तस्यापि नीचैरथ पक्षिजातिः श्यामच्छविः कश्चन काकजन्म नापूर्वदृश्यं क्षणिकं यदैक्षि चित्तं चकारादिविरुद्धकल्पम् अपूर्वदृश्यं न इदं तथापि चित्तं निरुद्धकल्पं चकार कालेन चाहं कविमानि चेतवाः व्यापारितः काव्यमिदं करोमि प्रथमश्लोकः नीलं खस्थलमावृणोति जलदः एतस्मात् पूर्वं किञ्चित् वक्तव्यं सर्वदा काकः शास्त्रेषु नाम तर्जनार्थम् उपयुज्यते तीर्थकाकः तीर्थध्वंसः करटः करटत्वं रट इत्यादिरूपेण परन्तु काकः किं निन्द्यः उत तस्य प्रशंसा अपि भवितुम् अर्हति इति अहमपि आरम्भे निन्दनमेव कृतवान् काकस्य अग्रे पश्यामः कथं जायते इति नीलं खस्थलमावृणोति जलदो नीरं पयो बिन्दुवत् काकः कश्चिदयं तु तीव्रगतिमान् नीडोन्मुखो दृश्यते लक्ष्मी तन्न वृथा भवेत् भृशमपां वृष्टिर्भवत्यन्ततः इत्थं लोकहितानुमानकलितं मोमुद्यते मे मनः द्वितीयश्लोकः काको मानसवत् सदैव चलितः नीचैस्तु खे दृश्यते जीवत्सुस्थिरगत्युपेतजलमुग् राराजते चोच्चकैः चैतन्योपममम्बरं तु न चलं यस्मान्न किञ्चित् परम् इत्थं नैजविवेचने न विमुखं सत्यार्थिमन्मानसम् तृतीयः कृष्णे कर्मणि तत्पराः करटतां यास्यन्ति केचिन्नराः शुभ्राभ्रोपमसत्क्रिया नरवराः सन्तापपीडापहाः नो शौक्ल्यं न च कृष्णतां भरतले तादृङ्नरायोगिनः योगसूत्रे वर्तते अकृष्ण अशुक्लकर्माणः योगिनः इति नो शौक्ल्यं न च कृष्णतां भरतले तादृङ्नरायोगिनः इत्थं कर्मिविभागतत्परतया मन्मानसं सक्रियम् चतुर्थः काकं भ्रंशयतीति लोकविदितं कश्चित्पि को वै सुखम् अभ्रभ्रंशनपाटवं तु मरुतां सर्वैरपि ज्ञायते कस्याद्भ्रंशनसाहसी तु वियतो धीरोपमानस्य ना इत्थं निर्भ्रमभावनिर्भरमिदं धैर्यान्वितं मन्मनः
एतावत् पर्यन्तमपि काकस्य दूषणं कृतम् अन्तिमश्लोकः काकस्य प्रशंसापि त्रैलोक्यं परिवेष्ट्यते तु वियता जाड्यान्वितं किन्तु तत् नानारूपवतः सदापि चलतः मेघस्य किं स्यात् चितिः कृष्णः कर्कशशब्दवान् करटकः किन्त्वेष चैतन्यभात् इत्थं चित्परमत्वबोधभरितं मन्मानसं चिन्मयम्।